ஹரி ஓம். இந்த பகவத்கீதா சிரிஸில் நம்ம இப்போ இந்த வீடியோவில் 8வது அத்தியாயத்தில் இருக்க முதல் 15 ஸ்லோகங்களை கற்றுக்கலாம். ஓம் ஸ்ரீ பரமாத்மனே நமஹ. அத அஷ்டமோத்யாயः அக்ஷரப்ரஹ்ம யோகः. அர்ஜுன உவாச்ச. अर्जुन उवाच. किं तद्ब्रह्म किमध्यात्मम्. किं तद्ब्रह्म किमध्यात्मम्. किं कर्म पुरुषोत्तम. किं कर्म पुरुषोत्तम. अधिभूतं च किं प्रोक्तम्. अधिभूतं च किं प्रोक्तम्. अधिदैवं किमुच्यते. अधिदैवं किमुच्यते. अर्जुन उवाच. किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम. अधिभूतं च किं प्रोक्तम्. अधिदैवं किमुच्यते. अधियज्ञः कथं कोत्र. अधियज्ञः कथं कोत्र. देहेऽस्मिन् मधुसूदन. देहेऽस्मिन् मधुसूदन. प्रयाणकाले च कथं. प्रयाणकाले च कथं. ज्ञेयोऽसि नियतात्मभिः. ज्ञेयोऽसि नियतात्मभिः. अधियज्ञः कथं कोत्र. देहेऽस्मिन् मधुसूदन. प्रयाणकाले च कथं ज्ञेयोऽस्मि नियतात्मभिः. श्रीभगवानुवाच. श्रीभगवानुवाच. अक्षरं ब्रह्म परमं. अक्षरं ब्रह्म परमं. स्वभावोऽध्यात्ममुच्यते. स्वभावोऽध्यात्ममुच्यते. भूतभावोद्भवकरो. भूतभावोद्भवकरो. विसर्गकर्मसंहितः. विसर्गकर्मसंहितः. श्रीभगवानुवाच. अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते. भूतभावोद्भवकरो विसर्गकर्मसंहितः. अधिभूतं क्षरो भावः. अधिभूतं क्षरो भावः. पुरुषश्चाधिदैवतम्. पुरुषश्चाधिदैवतम्. अधियज्ञोऽहमेवात्र. अधियज्ञोऽहमेवात्र. देहे देहभृतां वर. देहे देहभृतां वर. अधिभूतं क्षरो भावः. पुरुषश्चाधिदैवतम्. अधियज्ञोऽहमेवात्र. देहे देहभृतां वर. अन्तकाले च मामेव. अन्तकाले च मामेव. स्मरन्मुक्त्वा कलेवरं. स्मरन्मुक्त्वा कलेवरं. यः प्रयाति समद्भावं. यः प्रयाति समद्भावं. याति नास्त्यत्र संशयः. याति नास्त्यत्र संशयः. अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं. यः प्रयाति समद्भावं याति नास्त्यत्र संशयः. यं यं वापि स्मरन् भावं. यं यं वापि स्मरन् भावं. त्यजत्यन्ते कलेवरं. त्यजत्यन्ते कलेवरं. तं तमेवैति कौन्तेय. तं तमेवैति कौन्तेय. सदा तद्भावभावितः. सदा तद्भावभावितः. यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं. तं तमेवैति कौन्तेय. सदा तद्भावभावितः. तस्मात् सर्वेषु कालेषु। तस्मात् सर्वेषु कालेषु। मामनुस्मर युध्य च। मामनुस्मर युध्य च। मय्यर्पितमनो बुद्धिः। मय्यर्पितमनो बुद्धिः। मामे वैश्यस्य संशयम्। मामे वैश्यस्य संशयम्। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च। मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम्। अभ्यासयोगयुक्तेन। अभ्यासयोगयुक्तेन। चेतसा नान्यगामिना। चेतसा नान्यगामिना। परमं पुरुषं दिव्यं। परमं पुरुषं दिव्यं। याति पार्थानुचिन्तयन्। याति पार्थानुचिन्तयन्। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना। परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणमनुशासितारम्। कविं पुराणमनुशासितारम्। अनोरणीयां समनुस्मरेद्यः। अनोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम्। सर्वस्य दातारमचिन्त्य रूपम्। आदित्यवर्णं तमसः परस्तात्। आदित्यवर्णं तमसः परस्तात्। कविं पुराणम् अनुशासितारम्। अनोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम्। आदित्यवर्णं तमसः परस्तात्। प्रयाणकाले मनसाचलेन। प्रयाणकाले मनसाचलेन। भक्त्या युक्तो योगबलेन चैव। भक्त्या युक्तो योगबलेन चैव। भ्रुवोर्मध्ये प्राणमावेश्य सम्यक्। भ्रुवोर्मध्ये प्राणमावेश्य सम्यक्। स तं परं पुरुषमुपैति दिव्यम्। स तं परं पुरुषमुपैति दिव्यम्। प्रयाणकाले मनसाचलेन। भक्त्या युक्तो योगबलेन चैव। भ्रुवोर्मध्ये प्राणमावेश्य सम्यक्। स तं परं पुरुषमुपैति दिव्यम्। यदक्षरं वेदविदो वदन्ति। यदक्षरं वेदविदो वदन्ति। विशन्ति यद्यतयो वीतरागाः। विशन्ति यद्यतयो वीतरागाः। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये। तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये। यदक्षरं वेदविदो वदन्ति। विशन्ति यद्यतयो वीतरागाः। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य। सर्वद्वाराणि संयम्य। मनोहृदि निरुध्य च। मनोहृदि निरुध्य च। मूर्ध्याधायात्मनः प्राणम्। मूर्ध्यादायात्मनः प्राणम्। आस्थितो योगधारणाम्। आस्थितो योगधारणाम्। सर्वद्वाराणि संयम्य। मनोहृदि निरुध्य च। मूर्ध्याधायात्मनः प्राणम्। आस्थितो योगधारणाम्। ॐ इत्येकाक्षरं ब्रह्म। ओमित्येकाक्षरं ब्रह्म। व्याहरन् मामनुस्मरन्। व्याहरन् मामनुस्मरन्। यः प्रयाति त्यजन् देहं। यः प्रयाति त्यजन् देहं। स याति परमां गतिं। स याति परमां गतिम्। ओमित्येकाक्षरं ब्रह्म। व्याहरन् मामनुस्मरन्। यः प्रयाति त्यजन् देहं। स याति परमां गतिम्। अनन्यचेताः सततम्। अनन्यचेताः सततम्। यो मां स्मरति नित्यशः। यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ। तस्याहं सुलभः पार्थ। नित्ययुक्तस्य योगिनः। नित्ययुक्तस्य योगिनः। अनन्यचेताः सततं यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ। नित्ययुक्तस्य योगिनः। मामुपेत्य पुनर्जन्म। मामुपेत्य पुनर्जन्म। दुःखालयमशाश्वतम्। दुःखालयमशाश्वतम्। नाप्नुवन्ति महात्मानः। नाप्नुवन्ति महात्मानः। संसिद्धिं परमां गताः। संसिद्धिं परमां गताः। मामुपेत्य पुनर्जन्म। दुःखालयमशाश्वतम्। मामुपेत्य पुनर्जन्म। दुःखालयमशाश्वतम्। नाप्नुवन्ति महात्मानः। संसिद्धिं परमां गताः. இப்போ முதல்ல இருந்து 15வது ஸ்லோகம் வரைக்கும் நம்ம இப்போ ஒட்டுக்கா பாராயணம் பண்ணலாம்.